सर्वसाधनहीनस्य परादीनस्य सर्वतः पापपीनस्य दीनस्य श्रीकृष्णशरणं मम श्रीकृष्णशरणं मम संसारसुखसम्प्राप्तिसन्मुखस्य विशेषतः आहिर्मुहस्य सततं श्रीकृष्णशरणं मम श्रीकृष्णशरणं मम सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्णशरणं मम श्रीकृष्णशरणं मम संसारसर्पदष्टस्य धर्मभ्रष्टस्य दुर्मते लौकिकप्राप्तिकष्टस्य श्रीकृष्णशरणं मम श्रीकृष्णशरणं ममा विष्कृतस्वीयधर्मस्य कर्ममोहितचेतसः स्वरूपज्ञानशून्यस्य श्रीकृष्णशरणं ममा श्रीकृष्णशरणं मम संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमनसः श्रीकृष्णशरणं मम श्रीकृष्णशरणं ममा विवेकधैर्यभक्त्यादिरहितस्य निरन्तरं विरुद्धकरणासक्तेः श्रीकृष्णशरणं ममा श्रीकृष्णशरणं ममा विषयाक्रान्तदेहस्य वैमुख्यहृतसन्मतेः इन्द्रियान्वगृहीतस्य श्रीकृष्णशरणं मम श्रीकृष्णशरणं मम एतदष्टकपाठेन ह्यतदुक्तार्थभावनात् सेवको दैन्यमाप्नुयात् इति श्रीहरिहराचार्यविरचितं श्रीकृष्णशरणाष्टकम्